और बरे जय मंगलम जय नमः पार्वतीश्वर हर हर महादेव हर हर ओम सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रपात् स भूमिं विश्वतो ऋत्वाम् अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वसेस्थानः यदन्नेनातिरोहति एतावानश्च महिमाम् अथो ध्यायागुंश्च पुरुषः पादोऽस्यैहापवात् पुनः ततो विश्वञ्जक्रामत्व शासनानसने अभि तस्माद्धिराडजायत विराजपदि पुरुषः स जातो अत्यारिष्टत पश्चाद्भूमिमतो पुरः सत्पुरुषेण हविषा देवायज्ञमतन्वताम् वसन्तो अश्वाशिराज्यम् ग्रीष्मायुद्मशरद्दविः सप्ताशासन् परित्ययः त्रिसप्तः समिदकृताः देवायद्यज्ञं तन्मानः अबध्नन् पुरुषं पशुं तं यज्ञं वरेष्य प्रोक्षन् पुरुषं जातमग्रतः तेन देव अयजन्त साध्या ऋषयश्च ये तस्मात् दद्नात् सर्वाहुतः संवृतं पृषदाज्यं पशुं स्थागुंश्चक्रे वायुव्यान् अरण्यान् ग्राम्याश्च ये तस्मात् दद्नात् सर्वाहुतः रुचस्सामाजिजग्नीरे छन्दागुंशुजग्नीरे तस्मात् याजो तस्मादजायत तस्मादस्व अजायन्त एके चोपयादतः गावो जग्नीरे तस्मात् तस्माज्जात अजावयः तत्पुरुषं यददुः कथिता विकल्पयन् मुखं किमश्यकौ बाहो कावोरोपादा उच्छेते ब्राह्मणो शङ्कमाशत् भावो राजन्निकृतः पूर्वो तदश्य यद्वैषः पद्मागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुस्सूर्यो अजायत मकदिन्द्रश्चाग्निश्च प्राणद्वायुरजायत जय मंगलम जय नमः पार्वतीश्वर हर हर महादेव।